ಹರೇ ಶ್ರೀನಿವಾಸ ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ ರುದ್ರ ದ್ವಾದಶ ನಾಮ ಸ್ತೋತ್ರವನ್ನು ಪ್ರತಿನಿತ್ಯ ಪಠಿಸುವುದರಿಂದ ದಾಂಪತ್ಯ ಜೀವನವು ಸುಖಮಯವಾಗಿ ಮನೆಯಲ್ಲಿ ಸುಖ ಶಾಂತಿ ನೆಮ್ಮದಿ ನೆಲೆಸುತ್ತದೆ ಈಗ रुद्रद्वादशनामस्तोत्रोडोण अथ रुद्रद्वादशनामस्तोत्रं प्रथमं तु महादेवं द्वितीयं तु महेश्वरं तृतीयं शंकरं प्रोक्तं चतुर्थं वृषभध्वजम् पञ्चमं कृत्तिवासं च षष्ठं कामाङ्गनाशनं सप्तमं देवदेवेशं श्रीकण्ठं चाष्टमं तथा नवमं तु हरं देवं दशमं पार्वतीपतिम् रुद्रमेकादशं प्रोक्तं द्वादशं शिवमुच्यते एतद् द्वादश त्रिसन्ध्यं यः पठेन्नरः गोघ्नश्चैव कृतघ्नश्च भ्रूणः गुरुतल्पगः श्रिबालघातकश्चैव सुरापो व्रशलीपतिः सर्वं नाशयते पापं शिवलोकं स गच्छति शुद्धस्फटिकसङ्काशं त्रिनेत्रं चन्द्रशेखरं हिन्दुमण्डलमध्यस्थम् వందే దేవం ఇది రుద్ర ద్వాదశనామ స్తోత్రం సంపూర్ణం